श्रीगुरुभ्यो नमः। हरिः ओम्। परिप्रियादिभक्तनिर्भयां श्रीमत्यो हरिः शुभानो यादिकविक्रतुः तत्पक्षयाय पन्यसेजनाय दुष्टो अन्ये वीर्यसनिष्ठया शशूनुर्मातः शुचिर्जातो जाते अरोचयता महान् महीर्घामृताः ससप्तधीतिर्हितो नद्यो अजिन्वतध्रुवाः या एकमुक्षिवा भूः ता अभिसन्तमस्तुतं महेयुवानमाददो इन्द्रमिन्द्रतमो भृते अभिमन्युरमर्त्यः सप्तपश्यति वामहिः त्रिविधे वीरकर्पयता अभाकल्पे सुनः पुमस्तमांसि सोमयोध्याः तानि गुणारयङ्गनः नूनभ्यसेन दीयसे सूक्ताय साधया पदा रद्रवद्रो जयारुजाः पवमानाय स्तभोगामश्वं राशिवीरवता जनानां मेलां जना स्वाहा प्रस्वाना सोरथाः इवारवन्तो न श्रवश्रवाः सोमाः सोराय अप्रमुः हिन्वाना सोरथाः इव तदन्विरेकमस्त्योः करालासन्वारिणामिव राजानो न प्रस्तभिस्तोमाः स्तोमोभिरञ्जते यज्ञो न सप्तधात्रिभिः परिशुभानास इन्द्रो मदाय कर्मणाः गिरा सुधाकर सन्ति धारया आपानासो विवस्वतो जनन्तौ ससौभगम् सूरामनुभम्बितन्वते अपद्वारामदीनां प्रज्ञानिर्वन्ति कालवाः विष्णो हरसहायवाः समीचीना सहासते होतार सप्तजामयः प्रथमे कस्य विप्रणः नाभानाभिन्न आदते चक्षुश्चित्सूर्ये सजाः कवेरपत्यमादुहे कविप्रियातुलस्पदमध्वर्युभिर्वाहितं शोरः पश्यति चक्षसा उपास्मै गायतानः पवमानानेन्दवे अभिधेवाङ्गियक्षते अभिधे मधुना पयोधर्माणो अशिश्रयोः देवं देवाय देवयुः सरः पवस्वसङ्गवे सञ्जनाय समर्वते सन्नाचन्नो शरीरः अभ्रमेकस्वतमसे दृढाय दिविस्पसे सोमाय काकमर्दः हस्तच्युते विरक्तविष्णुतं सोमं पुरीतना मधावादावतामधु नाचेदुपसीदत तज्ञेतविस्तीडीतना इन्दुमिन्द्रे दधातना अमित्तः विचर्षणिः पवस्य सोमसङ्गवे देवेभ्यो अनुकामकृता इन्द्राय सोमपातवे मदाय परिषिच्यसे मनश्चिन्मनसस्पतिः पवमानसवीर्यं ह्रीं सोमलिनीनः इन्दमिन्द्रे दधातना हरिः ओम् नमः श्री सरस्वत्यै नमः श्री वेदपुरुषाय नमः श्रीमद्योगेश्वर याज्ञवल्क्याय नमः श्री सवित्रे सूर्यनारायणाय नमः श्री गुरुभ्यो नमः अदास्य पीतवर्णस्य यजुर्वेदोक्षसूत्रभे वामे पुरुषपाणिस्तु भूतिगो मण्डलप्रदः हरिः ॐ अशमन्नोर्जं पद्पादे
शिशरीयाणामद्भ्यः ओखादिभ्यो पानस्पातिभ्यो आधिसंभृतं पायाः तान्न एधामूर्जन् धत्तामारुताः सद्गोराराणा अश्वमौस्ते श्वन् मायेता ऊर्जन् विक्रमस्तन्ते शोमिच्छातु इमामे अदन इष्टागाधेनावाः सन्त्रेता चादाशाचादाशाचाशातन् चाशातन् चासाहसरन् चासाहसरन् चायोतन् चायोतन् जानीयोतन् जानीयोतन् चप्रायोतन् चार्बोधन् चन्यद्बोधन् चासामुदरश्चामध्ययन् चान्दश्चापरार्धश्चैतामे अगन इष्टागाधेनावाः सन्तवामुतरामुखमिल्लोके रेतावस्था रेता रेढ रेतुष्ठा